अथ षट्सप्ततितमः सर्गः तस्य तद्वचनम् श्रुत्वा रामस्याक्लिष्टकर्मणः अवाक्षिरास्तथाभूतो वाक्यमेतदुवाचः शूद्रयोन्यां प्रजातोऽस्मि तप उग्रम् समास्थितः देवत्वम् प्रार्थये राम सशैरो महायशः नौ वदे राम देवलोकजिगीषया शूद्रम् मां विद्धिकाकुत्स्थ शम्बूकम् नाम नामतः भाषतस्तस्य शूद्रस्य खड्गं सुरिचिरप्रभं निष्कृष्य कोशाद्विमलम् शिश्चिच्छेद राघव तस्मशूद्रे हे दवा सेंद्रा सागमान साधु साध्विकाकुत्स्थं ते शुर्मुहुर्मुवृष्टिर्मती दिव्याधिना पुष्पाणाम् वायुमुक्तानाम् सर्वतः प्रपपातः। सुप्रीताश्चाब्रुवन् रामम् देवाः सत्यपराक्रमम् सुरकार्यमिदम् देव सुकृतं ते महामते गृहाण च सौम्य इयं त्वमिच्छस्य रिन्दम स्वर्गभानि श्रुत्वा रामः सत्य सत्यपराक्रम उवाच प्राजलिर्वाक्यं सहस्राक्षर यदि देवाः प्रसन्ना मे द्विजपुत्र सजीवतु दिशन्तु वरमेतम् मे ईप्सितम् परमम् मम ममापचाराद्बालोऽसौ ममा ब्राह्मणस्यैकपुत्रकः का अप्राप्तकालः कालेन नीतो वैवश्वतक्षयम् तम् जीवयत भद्रं नो कर्तुमर्हथ द्विजस्य संश्रुतोर्थोमे मे जीवयिष्यामि ते राघवस्य तु तद्वाक्यम् श्रुत्वा विबुधसत्तमाः प्रत्यूचो राघवम् प्रीता देवाः प्रीतिसमन्वितम् निर्वृत्तो भवकाकुत्स्थ सोऽस्मिन्नहनि बालकः जीवितं प्राप्तवान् भूयः समेतश्चापि बन्धुभिः यस्मिन्मुहूर्ते काकुत्स्थ शूद्रोऽयम् विनिपातितः तस्मिन्मुहूर्ते बालोऽसौ जीवेन समयुज्यत स्वस्ति प्राप्नुहि भद्रन्ते ते साधुयामनरर्षभ अगस्त्यस्याश्रमपदम् द्रष्टुमिच्छामि राघव तस्य दीक्षा समाप्ता हि ब्रह्मर्षेः सुमहाद्युतेः द्वादशम् हि जलशय्याम् समासतः काकुत्स्थ तद्गमिष्यामो मुनिम् समभिनन्दितुम् त्वम् चापि गच्छ भद्रम् ते द्रष्टुम् तमृषि सत्तमम् स तथेति प्रतिज्ञाय देवानाम् रघुनन्दन आरुरोहविमानन्तम् पुष्पकम् ह्रेमभूषितम् ततो देवाः प्रयातास्ते विमानैर्बहुविस्तरैः रामोऽप्यनुचगामाशु कुम्भयोनेस्तपोवनम् दृष्ट्वा तु सम्प्राप्तान् अगस्त्यस्तपसां निधिः अर्चयामास धर्मात्मा सर्वांस्तानविशेषतः प्रतिगृह्य ततः पूजाम् सम्पूज्य च महामुनिम् जग्मुस्ते त्रिदशा हृष्टा नागपृष्ठं सहानुगाः गते शुते शुका कुष्टः पुष्पकादवरुयय च ततो विवादया मासो अगस्त्यं ऋषि सत्तमं सो विवाद्य महात्मनं आतिथ्यम् परमम् प्राप्य निशसादनराधिपः तमुवाच महातेजाः कुम्भयोनिर्महातपाः स्वागतम् ते नरश्रेष्ठ दिष्ट्या प्राप्तोऽसि राघव त्वम् मे बहुमतो राम गुणैर्बहुभिरुत्तमैः अतिथिः पूजनीयश्च मम राजन्हृदि स्थितः सुराहि कथयन्ति त्वा मा शूद्रघातिनम् ब्राह्मणस्य तु धर्मेण त्वया जीवापितः सुतः उष्यताम् चेहरजनीम् सकाशे मम राघव प्रभाते पुष्पकेण त्वं गन्तासि पुरमेव हि त्वं हि नारायणः श्रीमान्स्त्वयि सर्वं प्रतिष्ठितम् त्वं प्रभुः सर्वदेवानां पुरुषस्त्वं सनातनः इदं चाभरणं सौम्य निर्मितं विश्वकर्मणा दिव्यम् दिव्येन वपुषा दीप्यमानम् स्वतेजसा प्रतिगृह्णीष्व काकुत्स्थ मत्प्रियम् कुरु राघव दत्तस्य हि पुनर्दाने फलमुच्यते भरणे हि शक्तः फलानाम् महतामपि त्वम् हि शक्तस्तारयितुम् सेन्द्रानपि दिवौकसः प्रदास्ये विधिवत् तत्प्रतीच्छ नराधिप अथोवाच महात्मान मिक्ष्वाकूणां महारथः रामो मतिमताम् श्रेष्ठः क्षत्रधर्ममनुस्मरन् प्रतिग्रहोऽयम् भगवन् ब्राह्मणस्याविगर्हितः क्षत्रियेण कथं विप्र प्रतिग्राह्यम् भवेत्ततः प्रतिग्रहो हि विप्रेन्द्र क्षत्रियाणां सुगर्हितः ब्राह्मणेन विशेषेण दत्तं तद्वक्तुमर्हसि एवमुक्तस्तु रामेण प्रत्युवाच महान्दृषिः आसन्कृतयुगे राम ब्रह्मभूते पुरायुगे अपार्थिवाः प्रजाः सर्वाः सुराणाम् तु शतक्रतुः ताः प्रजा देवदेवेशम् राजार्थम् समुपाद्रवन् सुराणाम् स्थापितो राजा त्वया देवशतक्रतुः प्रयच्छस्मासु लोकेश पार्थिवम् नरपुङ्गवम् यस्मै पूजाम् प्रयुञ्जाना दूतपापाश्चरेमही नो बसामो विना राज्ञा एष नो निश्चयः परः

यतो जातः क्षुपो नृपः तम् ब्रह्मालोकपालानाम् समांशैः समयोजयत् ततो ददौ नृपम् तासाम् प्रजानामीश्वरम् क्षुपम् तत्र इन्द्रेण च भागेन महीमाज्ञापयन् नृपः वारुणेन तु भागेन वपुः पुष्यति पार्थिवः कौवेरेण तु भागेन वित्तपाभाम् ददौ तदा यस्तु याम्यो भवद्भागस्तेन शास्ति स्म सः प्रजाः तत्रैन्द्रेण नरश्रेष्ठ भागेन रघुनन्दन प्रतिगृह्णीष्वभद्रं ते तारणार्थम् मम प्रभो तद्रामः प्रतिजग्राह मुनेस्तस्य महात्मनः दिव्यमाभरणम् चित्रम् प्रदीप्तमिव भास्करम् प्रतिगृह्य ततो रामस्तदाभरणमुत्तमम् आगमम् तस्य दीप्तस्य प्रष्टुमेवोपचक्रमे अत्यद्भुतमिदं दिव्यम् वपुषायुक्तमद्भुतम् कथं वा भवता प्राप्तम् कुतो वा केनवाहृतम् कौतूहलतया ब्रह्मन् पृच्छामि त्वाम् महायशः आश्चर्याणाम् बहूनाम् हि परमको भवान् एवम्ब्रुवतिकाकुत्स्थे मुनिर्वाक्यमथा ब्रवीत् शृणुराम यथा वृत्तं पुरा त्रेतायुगे युगे, युगे। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे षट्सप्ततितमः सर्गः